का नंबर 1 अल्ट्राटेक। विद्या नाम नरस्य कीर्तिरतुला भाग्यक्षये चाश्रयः धेनुः कामदुघा रतिश्च विरहे नेत्रं तृतीयं च सा सत्कारायतनं कुलस्य महिमा रत्नैर्विना भूषणम् तस्मादन्यमुपेक्ष्य सर्वविषयं विद्याधिकारं कुरु। आम् अयि विविध विद्या वल्लरी वृताः प्रियाः प्रियतापराः दर्शकाः सत्कर्तव्यं साधिकारं च सर्वान् सत्कर्तुं सप्रणामम्। वयमुपस्थिताः भवतां समक्षं वार्तावल्याः नूतनाङ्कं प्रस्तोतुम्। नारायण दत्तेन सह अहं लता अपि उपस्थिता अस्मि। दर्शकाः विद्वान् विद्यावान् ज्ञानी पंडितः वा वस्तुतः स एव यः भवति निष्कामः। अथ ईदृशमेव भावगुल्मं श्रीमद्भगवद्गीतातः उपस्थापयितुं तत्परः अस्ति अस्मदीय वार्तावली वल्लरी रूपः आद्यः सुभाषित प्रभागः। जिसके समस्त कार्य कामना और संकल्प से रहित है, उस ज्ञान रूप अग्नि के द्वारा भस्म हुए कर्मों वाले पुरुष को ज्ञानीजन पंडित कहते हैं। The wise call him a sage, for whatever he undertakes is free from the motive of desire, and his deeds are purified by the fire of wisdom. शोभनम बुधाः तु वदन्ति तमपि जनं विवेकिनं यः अतीतं भविष्यं च तथा न विचार्य केवलं वर्तमानं प्रति भवति दत्तचित्तः। वर्तमाने यदि दत्तचित्तत्वम् अपेक्षन्ते भवन्तः अपि दर्शकाः तर्हि नित्यशः प्रतिसप्ताहं दर्शनीयाः संक्षिप्तीकृताः परं प्रमुखाः प्रवाहिन्यः वार्ताः। अरुणाचल प्रदेशस्य तवांग क्षेत्रे चीन देशीय सैनिकैः सह संघर्ष विषये संसदः द्वयोः सदनयोः केन्द्रीय रक्षामन्त्री राजनाथ सिंह उक्तवान् यत् भारतीय सैनिकैः चीन देशीय सैनिकातिक्रमणेन सह एकपक्षतः विफलीकृतः यथास्थिति परिवर्तन प्रयासः। एतदपि उक्तवान् असौ यत् चीन सैनिकान् स्वनियत स्थानकं प्रत्यागन्तुं बाध्यान् कृतवन्तः अस्मत् सैनिकाः। केन्द्रीय गृहमन्त्री अमित शाहो वदत् यत् नरेन्द्र मोदी प्रशासनकाले कश्चिदपि न ग्रहीतुं शक्नोति भारतस्य भूमिलेशमपि। राजीव गान्धी प्रतिष्ठानाय चीन दूतावासात् 35 लक्षाधिकैककोटि रूप्यकाणाम् अनुदानं FCRA इत्येतदन्तर्गतम् अनुचितम् इत्यपि उक्तम्। राष्ट्रीय ऊर्जा संरक्षण दिवसे आयोजिते कार्यक्रमे ऊर्जा संरक्षणे उत्कृष्ट योगदानकर्तृ संस्थानानि संघटनानि च पुरस्कृतवती राष्ट्रपति पदासीना द्रौपदी मुर्मुः। समारोहे सा ईवी यात्रा इत्येतत् सम्बद्धं पटलं प्रवर्त्य प्रदत्तवती ऐषमः राष्ट्रियोर्जा संरक्षण पुरस्कारानपि। विदेशमन्त्री डॉक्टर एस जयशंकरः ट्रस्टीशिप काउंसिल इत्येतदुपवेशने प्रोक्तवान् यत् संयुक्त राष्ट्रिय शान्तिलक्ष्याय वर्धन्ते सततमाह्वानानि। सशस्त्र समूहानाम् आतङ्किनाम् अन्ताराष्ट्रिय संघटितापराधानां च प्रतिभागितया शान्त्यभियानेषु उत्पन्नः प्रतिकूल प्रभावः। विजय दिवसावसरे राष्ट्रिय समर स्मारके हुतंगतेभ्यः वीरेभ्यः श्रद्धाञ्जलिमार्पयत् रक्षामन्त्री राजनाथ सिंहः। 1970-तमे दिसम्बर मासस्य 16 दिनाङ्के भारत पाक युद्धे भारतीय सैन्य विजय स्मृतौ आमान्यते प्रतिवर्षं दिनमिदम्।
बिहारस्य छपरा जनपदे प्रायः 39 जनाः दिवङ्गताः विषाक्तमद्य सेवनेन, अनेके च रुजाक्रान्ताः। राज्ये मद्यारोधमतिरिच्य एतद् घटना सन्दर्भे विपक्षिदलैर्नीतीश प्रशासनस्य विधिव्यवस्था समाक्षिप्ता प्रश्नवचोभिः। काशी तमिलनाडु राज्ययोर्मध्ये प्राचीन ज्ञान विज्ञान सभ्यतागत सम्बद्धं पुनरन्वेष्टुं नवम्बर मासस्य विगत 17 दिनाङ्कात् वाराणस्यां सम्पन्नो मासावधिको निश्चीयमानः काशी तमिल संगममिति कार्यक्रमः। वस्तुतः स्वातन्त्र्यामृत महोत्सवान्तर्गतं भारत प्रशासनस्य प्रथमं सोपानं वर्तते महोत्सवोऽयम्। ताम्रकूट मुक्त क्षेत्रं घोषितं देहली स्थितम् अखिल भारतीय आयुर्विज्ञान संस्थानम् 200 रूप्यकात्मक दण्डेन सह दण्ड्यापराधत्वेन स्वीकरिष्यते एतदुल्लङ्घयिता। पलायितकस्य हीरक व्यापारिणो नीरव मोदिनः प्रत्यर्पणादेशं विरुध्य अनुमति प्रापणाय अध्यर्थिता याचिका निरस्ता। ब्रिटेन देशस्य लण्डन स्थितेन उच्च न्यायालयेन विश्वासघात धनशोधनारोप प्रकरणं लक्ष्यीकृत्य अभियोगाय वाञ्छितो नीरव मोदी भारते। नारायण दत्त वार्ता जगति वार्ताः तु बहुधा राजनीत्यर्थ नीत्यादिभिः एव नीताः आनीताः च दरीदृश्यन्ते। एतत्तु सत्यं लते। वस्तुतः न बहुधा परम एकधा द्विधा त्रिधा चतुर्धा तु प्रतिपक्षम् अध्यात्म संस्कृत संस्कृत्यादि क्षेत्रैः नीताः नायिताः अपि वार्ताः प्रस्तुमः एव। आम्, अतएव अद्य अध्यात्म क्षेत्रतः आरभ्य संस्कृति सम्बद्धं समग्रमपि संसारम् उत्प्रेरितवान् यः तमेव आधृत्य वृत्तविशेषं प्रस्तोतुं वयं सिद्धाः। स्वामिनारायण संप्रदायस्य पंचम गुरोः प्रमुख स्वामिनः अध्यात्मयात्रा स्मारकः तदीय शताब्दी समारोहावसराश्रितः च वृत्तविशेषः एषः। सनातन भारतीय संस्कृतेः अन्यतमाः सत्पुरुष शिरोमणयः मंगल भावैः जनजनेषु आध्यात्मिक दिव्य चेतना प्रसारकाः वेदोपनिषत् तत्त्वस्य अक्षर पुरुषोत्तम दर्शनस्य विश्वमंगल हेतवे प्रसारे निरताश्च प्रमुख स्वामी महाराज वर्याः आसन् विश्व समुदायस्य आदर्शाः प्रियाश्च। प्रमुख स्वामी महाराजाः वस्तुतः आध्यात्मिक पुरुषाः आसन्। तैः वैदिक सनातन धर्मस्य पोषणं कृतं, रक्षणं कृतं, संवर्धनं च कृतं। तेषां जीवने अस्माकं या वैदिकी संस्कृतिः वर्तते तस्याः संस्कृतेः सर्वेपि गुणाः आसन्। तैः अस्माकं संन्यास परम्परायाः रक्षणं कृतं, त्याग परम्परायाः रक्षणं कृतं। युवानः दीक्षिताः, तैः संस्कृत भाषायाः अपि रक्षणं कृतम्। अस्माकं दिव्यशास्त्राणां रक्षणं कृतं। सारंगपुर मध्ये संस्कृत पाठशालायाः स्थापना कृता। न केवलं सारंगपुरे किन्तु सर्वस्मिन्नपि विश्वे तैः संस्कृतस्य प्रचारः कृतः, शास्त्राणां प्रचारः कृतः। अस्माकं विविधाः विद्याः सन्ति, तासां प्रचारः कृतः। तदपि गुरुकुल पद्धत्या संस्कृत माध्यमेन तैः अद्भुतरीत्या एतत् सर्वं कार्यं कृतं वर्तते। सद्य एव अहमदाबाद नगरे प्रमुख स्वामी महाराजस्य जन्म शताब्दी महोत्सवायोजनं प्रधानमन्त्रिणा नरेन्द्र मोदिना भव्यतया उद्घाटितम्। ब्रह्मस्वरूप प्रमुख स्वामी महाराजानां भव्य दिव्य नव्य शताब्दी महोत्सवस्य मंगल शुभारंभम् अहं करिष्ये। दिव्यतया च श्रद्धालुभिः सत्पुरुष चरणाः एते स्मृताः। नव्यतया च भारतीय संस्कृतेः निदर्शनम् अखिल विश्व समक्षं च समुपस्थापितम्। यूएन में भी, संयुक्त राष्ट्र में भी प्रमुख स्वामी जी के शताब्दी समारोह मनाया गया और ये इस बात का सबूत है
कि उनके विचार कितने शाश्वत है, कितने सार्वभौमिक है, और जो हमारी महान परंपरा संतों के द्वारा प्रस्थापित वेद से विवेकानंद तक जिस धारा को प्रमुख स्वामी जैसे महान संतों ने आगे बढ़ाया, वो वसुधैव कुटुंबकम की भावना आज शताब्दी समारोह में उसके भी दर्शन हो रहे हैं। जनमंगलदायकेन प्रमुख स्वामी महाराजेन स्वकीये जीवने सदैव भारतीय शुभ्र विचार संवर्धनार्थं शास्त्र सुशिक्षा, सत्पुरुष दीक्षा, आत्मसंयम परीक्षा चेत्यादि विषयेषु गहन दृष्टिः संप्रसारिता। अधिविश्वं मंदिर विनिर्माणस्य विशिष्टा परंपरा एतेन एव स्वीय समृद्ध भावैः प्रतिजनं यावत् अस्ति संप्रापिता। संस्कृत संस्कृति सेवनाय प्राचीन गुरुकुलीय शिक्षा आवश्यकी, इयमपि प्रमुख स्वामी महाराजस्य आसीत् संकल्पना। शताब्दी महोत्सवे एतस्मिन् देशात् विदेशेभ्यश्च समागत्य श्रद्धालुजनाः अनुसन्धातारश्च सुविज्ञाः भविष्यन्ति यत् वस्तुतः कथं विश्वमञ्चे भारतीय संस्कृति समुल्लासे देदीप्यमानाः सन्ति प्रमुख स्वामी महाराजानां शाश्वतिकाः विचाराः। साधु स्वामिनारायणीय प्रमुख स्वामिनः अथ च समेषां हि स्वामिवर्याणां सुकृत्यानि नूनं भारतीय संस्कृति समुन्नयनाय समये समये अपेक्षितानि एव। अपेक्षा तो भारतीय संस्कृति समुन्नयनाय विविधे कालखंडे एव अजायत जायते अपि। अतएव संस्कृति तत्त्वैक्यं प्रदर्शयितुं तत्परं काशी तमिल संगमम् अथ क्षेत्र भाषादि संगम स्वरूपं कार्यक्रमादिकं प्रस्तोतुं संगम समुपस्थितान् एव जनान् साक्षात् कुर्मः वयम्। एतस्मिन्नेव क्रमे अस्मदीया हिंदी वार्ताहरा ममता चोपड़ा संस्कृतां युवशोधकर्त्रीं गायत्रीं साक्षात्कृतवती तत्र काशी तमिल संगमे। वार्तावली में आज हमारे साथ हैं गायत्री श्रीधरन, जो पीएचडी के स्कॉलर हैं और काशी तमिल संगमम में एक यूथ डेलीगेट के तौर पर इस वक्त काशी में है, और हम भी यहाँ काशी के दशाश्वमेध घाट पर गंगा के तीरे यहाँ मौजूद हैं। और गायत्री, बहुत बहुत स्वागत आपका वार्तावली में। नमस्ते। नमस्ते गायत्री, सबसे पहले क्योंकि आप संस्कृत जानती हैं, आपने संस्कृत पढ़ी है, आप संस्कृत भारती के सदस्य हैं और संस्कृत के फैलाव के लिए भी काम करते हैं, तो सबसे पहले मैं ये बताइए, जो काशी तमिल संगमम है, यूथ डेलीगेट काशी आया हुआ है, क्या एहसास है आप यूथ के इस संगमम को लेकर? नमस्कारः, सादरं प्रणमामि। मम नाम गायत्री। अहम् अधुना काशीक्षेत्रे अस्मि। मया सह बहवः छात्राः तमिळ्नाडु राज्यतः अत्र काशीपुरीं प्राप्तवन्तः। काशीपुरी मोक्षपुरी एव, अतः अत्र अस्माकं केन्द्रप्रभुत्वेन आयोजितं कृतमस्ति एक उन्नतकार्यक्रमः काशी तमिळ् संगमम् इति। कार्यक्रमेऽस्मिन् बहवः मुख्य अंशाः वर्तन्ते। ते तु भारतीयपारम्पर्यस्थलानां दर्शनं, गंगारथी वैभवम्, अयोध्यागमनम्, अस्माकं माननीय प्रधानमन्त्रिवर्याणां सम्भाषणं, विविध संसदः इत्यादि। आसु संसत्सु वयं तमिळ् भाषायाः तथा काश्याः मध्ये प्रचलित संस्कृति संबंध विषयाणां चर्चा भवति। कार्यक्रमम् अयम् अस्माकं माननीय प्रधानमंत्री श्री नरेंद्र मोदी वर्याणां दृष्टिः श्रेष्ठ भारत, एक भारत श्रेष्ठ भारत इति अस्य प्रयासस्य सिद्धिः निश्चयेन भवति इत्येव मम विश्वासः। अतः एतादृश कार्यक्रमस्य आयोजनं कृतवन्तः सर्वेभ्यः
मम हार्दिक शुभाकांक्षाः धन्यवादाः च वन्दे भारतमातरम्। लेकिन आप जैसे संस्कृत में बहुत अच्छे से आपने अपनी बात को सामने रखा है, ये संगमम जरूरी है। हम सब कहते हैं कि एक भारत श्रेष्ठ भारत की सोच को ये मजबूत करेगा। आप यंगस्टर्स, यूथ भी क्या इसको ऐसे ही समझ रहे हैं कि ये संगमम वाकई जैसे काशी और तमिल संस्कृति के संबंधों को सामने लेकर आ रहा है, तो कितनी महत्वपूर्ण पहल के तौर पर देखते हैं आप यंगस्टर्स इसे? भारतीय युवकानां तथा युवतीनां कृते अस्य कार्यक्रमस्य द्वारा एक महोन्नत अवगमनं भवति इत्येव मम अभिप्रायः। किमर्थम् इत्युक्ते बहवः युवकाः वा भवतु युवत्यः वा भवतु तमिळ्नाडु राज्यतः यः आगच्छन्ति तेषां एक मानसिक अवगमनं न भवति काश्याः तथा तमिळ् भाषायाः सम्बन्धः कः इति। अतः प्राचीनकालतः एव अस्माकं तमिळ् भाषायाः काश्याः मध्ये सम्बन्धः अस्ति एव। अतः अस्य सम्बन्धस्य अवगमनं युवकानां युवतीनां भवितव्यम् इति कारणस्य फलमेव अस्य कार्यक्रमः, अयं कार्यक्रमः काशी तमिळ् संगमम्। तो काशी तैयार है, आप तमिल मेहमानों का स्वागत कर रही है। ऐसे में आप लोग क्या कुछ ऐसा है जो काशी में एक्सप्लोर करना चाहेंगे, चाहे वो खान पान की बात हो या हस्तशिल्प की बात हो? सब कुछ करना है हमें। प्रथमं गंगामातुः दर्शनं करणीयं। किमर्थम् इत्युक्ते गंगायाः वैभवम् अतिश्रेष्ठमस्ति। संस्कृते गंगायाः महत्त्वं अधिकं दत्तमस्ति। पुराणे वा भवतु इतिहासे वा भवतु बहवः शास्त्र पाठे वयम् एतदेव पठामः, गंगामातुः वैभवमेव पठामः। अतः गंगामातुः वैभवं, गंगा आरती दर्शनं करणीयम् अस्माकं। विविध भक्षणमपि खादामः इति मनसि इच्छा अस्ति, किन्तु तस्य उपरि अयोध्यागमनमस्ति। अत्र गंगायां तीर्थस्नानं करणीयम् इति अस्ति। तादृश बहवः चिन्तनम् अस्ति, किन्तु कस्य संभवं भवति इति संदेहः एव अधुना। नहीं, हम ये उम्मीद करते हैं कि आप जो बोल रही हैं, जो सोच रही हैं, वो जरूर आप लोग कर भी सकें और तमिल काशी संगमम का संदेश आप यूथ पूरे देश तक फैलाएं, यही हम उम्मीद करते हैं। बहुत बहुत शुक्रिया गायत्री, वार्तावली में हमसे बात करने के लिए। नमस्कारः। शोभनम् काशी तमिल संगमं लक्ष्यीकृत्य नूनं संगच्छन्ते युवानः अपि संगच्छध्वं संवदध्वम्। संवो मनांसि जानताम् एवं भूतानि वचनानि अनेकानि हि सदर्शनं भारतीय ज्ञान गौरव ख्यापकानि इत्यपि कः न जानीयात्। सत्यं दर्शकाः सदर्शनं भारतीय ज्ञान गौरव ख्यापकाः न केवलं बहु प्राक्कालिकाः एव ऋषयः बभूवुः, अपितु अपेक्षया आधुनिकाः अपि दरीदृश्यन्ते एव। सुहृद्दर्शकाः तादृशेषु एव आधुनिकेषु ऋषिषु ऋषिकल्पेषु वा अरविन्दो नाम्ना अधिक प्रसिद्धः अरविन्द घोषः विराजते। पुदुचेर्याः ओरोविल् नाम क्षेत्रं हि दार्शनिकस्य धीमतः अरविन्दस्य साधनास्थलरूपेण सुविख्यातम्। एतस्मिन्नेव सुविख्याते साधनास्थले अनतिचिरमेव जातः उपस्थितः अस्मदीयः सहयोगी मुकुलः द्विवेदी। तर्हि पश्यामः तत् साधितम् अरविन्द साधनास्थल ख्यापकं वृत्तम् एतत्। भारतस्य दक्षिणे तमिलनाडु राज्यं निकषा स्थितः अस्ति केन्द्रशासित प्रदेशः पुदुच्चेरी इति। तमिळ भाषा परकस्य पुदुच्चेरी शब्दस्य अभिप्रायः अस्ति नूतनः ग्रामः। पूर्वं तु पुदुच्चेरी फ्रांसस्य उपनिवेशत्वेन आसीत्, यत्र अद्यापि फ्रांसस्य स्थापत्यस्य शिल्पस्य च अनेकानि उत्कृष्टानि उदाहरणानि द्रष्टुं शक्यन्ते। अत्र स्थितानि एतानि पीतवर्णात्मकानि भवनानि तत्कालीन फ्रांस प्रशासनस्य अन्तर्गतानि स्थापितानि आसन्।
तत्रैव श्वेतवर्णात्मकानि एतानि भवनानि भारतप्रशासनस्य अन्तर्गतानि सन्ति। पुदुच्चेरी नगरस्य क्यूरियो सेंटर नामके एतस्मिन् प्रतिष्ठाने विभिन्नानि वस्तूनि संगृहीतानि सन्ति। एकतः तु एतत् नगरं सुदूरं यावत् प्रसृतेषु समुद्रतटेषु पर्यटनाय प्रसिद्धम् अस्ति। अपरतः एषा भूमिः अध्यात्मनिष्ठ भारतीय संस्कृतिद्वारा सञ्चिता अस्ति। अचिरम् एव देशेन यस्य श्रेष्ठ विचारकस्य योगी प्रखर राष्ट्रवादिनः 50-अधिकैकशततमी जन्म जयन्ती आचरिता, तस्यैव श्रीमतः अरविन्द घोष वर्यस्य उत औरोबिन्दोः आध्यात्मिक साधनायाः केन्द्रत्वेन अस्ति सुविख्यातं पुदुच्चेरी नगरम्। विश्वस्य अनेकेषां देशानां जनाः श्रीमतः औरोबिन्दो वर्यस्य जीवन दर्शनेन प्रभाविताः अभवन्। तेषु एव एका आसीत् फ्रांस मूलस्य मिरा एल्फसा इत्येषा। एषा महिला गहनाध्यात्मिक क्षेत्रे अभिरुचिं सन्धत्ते स्म। सहैव सा एका योग शिक्षिका अपि आसीत्। सैषा फ्रांस देशस्था योगिनी श्री औरोबिन्दो वर्यस्य सम्पर्कं सम्प्राप्तवती, अथ गुरोः अरविन्द वर्यस्य प्रमुखानुयायिनी अभवत्। एषा हि खलु समयेन अनुयायिभिः द मदर इति नाम्ना सम्बुध्यते। द मदर इत्येषा योगिनी विगत शताब्द्याः 68तमे वर्षे तादृश ग्रामस्य नगरस्य वा स्थापनां कृतवती, यस्य उद्देश्यं मानवीयैकतायाः अनुभूतिः अस्ति। एतत् स्थलं साम्प्रतं सकलेऽपि विश्वे ऑरोविल नाम्ना अभिज्ञायते। फ्रांस भाषायाः एतस्य शब्दस्य अभिप्रायः अस्ति सिटी ऑफ डॉन, अर्थात् प्रत्युषस्य नगरी। ऑरोविल स्थिते विजिटर्स सेंटर इत्येतस्मिन् केन्द्रे एतस्याः संस्थायाः उद्देश्यं लिखितम् अस्ति यत् ऑरोविल इत्येतत् तादृक सार्वभौमिक नगरस्य ग्रामस्य वा रूपेण स्थापितम् अस्ति, यस्मिन् सर्वेषां देशानां स्त्रियः पुरुषाः सर्वेभ्यः सम्प्रदायेभ्यः राजनीतिक सीमाभ्यः राष्ट्रियतायाः सीमाभ्यः आगच्छन्तु, अथ प्रेम सौहार्द भावेन निवसन्तु। 20 वर्ग किलोमीटर मिते प्रसृते एतस्मिन् भूक्षेत्रे वर्तमान समये 60 देशानां 300तः अपि अधिकाः जनाः निवसन्ति। एते सर्वे जनाः एक समुदाय रूपेण अत्र निवसन्ति, अथ शिक्षा कला सामाजिक कार्येषु स्वीयं योगदानं कुर्वन्ति। अत्र स्थितः सोलर किचन इत्येषः सौरोर्जया सञ्चालितः महानसः अस्य नगरस्य आकर्षणेषु अन्यतमः अस्ति। अत्र प्रतिदिनम् अनेके जनाः भोजनं कुर्वन्ति। ऑरोविल इत्येतस्य केन्द्रबिन्दुः अस्ति अत्र स्थितं मातृमन्दिरम्। यद्धि पर्यटकेभ्यः आकर्षणस्य केन्द्रं तु अस्ति एव, सहैव साधनायाः तपस्थलम् अपि अस्ति। एतत् मन्दिरम् ऑरोविल नगरस्य आत्मा इति कथ्यते। यदा वयम् एतत् मन्दिरं बहिष्टात् पश्यामः तर्हि एकः विशालः स्वर्णगोलकः दृष्टिगोचरी भवति, यः धरायाः बहिः निर्गच्छन् प्रतीयते। एषः नवचेतनायाः जन्म प्रतीकत्वेन अस्ति। मातृमन्दिरात् बहिः एकं बृहत् उद्यानम् अस्ति, यत् हि 12 विभिन्न भागेषु विभक्तम् अस्ति। एतस्य मन्दिरस्य अन्ते अस्ति श्वेत स्फटिक काचस्य गोलकः। मातृमन्दिरे यस्मात् कस्मात् अपि धर्मात् सम्प्रदायात् वा आगच्छन्तु जनाः ध्यानस्य अभ्यासं कर्तुं शक्नुवन्ति। सहैव ऑरोविल नगरे स्थितः अस्ति एकः संग्रहालयः, यत्र अनेकानि कला सम्बद्धानि वस्तूनि द्रष्टुं शक्यन्ते। श्री औरोबिन्दोः जीवन दर्शनम् आधृत्य निर्मितम् ऑरोविल नगरं निश्चित रूपेण सकले विश्वे मानवतायाः चेतनां प्रसारयति, यत् हि प्रत्येकस्मै जनाय दर्शनीयम् अनुकरणीयं च अस्ति। पुदुचेर्यां स्थितः एषः ऑरोविल नाम्नः ग्रामः निश्चित रूपेण संस्कृतेः स्थापत्यकलायाः एकम् उत्कृष्टम् उदाहरणम् अस्ति, यत्र 60तः अधिकदेशेभ्यः जनाः निवसन्ति। अत्र संस्कृतेः भारतीय संस्कृतेः प्रचारार्थम् अहर्निशं कार्यं कुर्वन्ति। एतत् निश्चप्रचमेव वसुधैव कुटुम्बकस्य सिद्धान्तस्य अनुसरणं करोति। मुकुलः द्विवेदी, वार्तावलिवृत्तं, डीडी न्यूज़। सम्यक् लते
तावद् एवं वृत्तविशेषैः अन्वितायां वार्तावल्यां सम्प्रति समयः अस्ति विशेषस्मारणस्य। आम्, गीतानुवादस्पर्धायै स्वीयानुवाद प्रविष्टिप्रेषणाय स्मार्यते अस्माभिः गीतमेतत्। मेरा दिल ये पुकारे आजा, मेरे गम के सहारे आजा, भीगा भीगा है समा, ऐसे में है तू कहाँ, मेरा दिल ये पुकारे आजा। दर्शकाः लता मंगेशकर स्वरभूषितस्य एतस्य गीतस्य अनुवादम् आधिक्येन प्रेषयेयुः अनुवादकाः परं दिनद्वयाभ्यन्तरे एव इति सविनयं विनिवेदनम्। ततः वार्तावल्याः अग्रिमे एव अंके निर्णायकमण्डलविनिर्णीतं गीतानुवादस्पर्धायाः विजेत्री नाम ख्यापयिष्यामः। अयि वार्तावली वीक्षकाः, समयः सम्प्राप्तः अस्ति अधुना एतमङ्कम् उपसंहर्तुं भवदीयानुज्ञापनस्य। परं दर्शकाः भवदीयाः प्रतिक्रियाः अपि व्यग्रतापूर्वकं प्रतीक्ष्यन्ते अस्माभिः इति इह पुनः ज्ञापयामः। अस्तु, अधुना तु प्रयामः वयं वार्तावल्याः नूतनाङ्कं सज्जीकर्तुम्। तावत् सुरम्ये सङ्गीते सर्वे सदा रमन्ताम्। संस्कृतमपि सर्वं समे समालम्बन्ताम्। नमो नमः। यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वं यक्षमन्तः प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु।